भाषाविज्ञानस्याङ्गानि। अस्मिन् अध्ययने ध्वनीनामुच्चारणस्य, अक्षराणां, शब्दानां, पदानां, वाक्यानां च संरचनायाः विवेचनं क्रियते। एकं ध्वनिविज्ञान सम्पूर्णा भाषा ध्वन्याश्रिता भवति। यथा क स्वरयन्त्रं, ख मुखं, ग जिह्वा, घ ताल्वादिकं च। तदनन्तरं ध्वनीनामुच्चारणस्थानस्य उच्चारणप्रयत्नस्य दृष्ट्यापि वर्गीकरणं क्रियते। महर्षिणा द्वे पदविज्ञानं पदपदार्थनिरूपयता सुप्तिङन्तं पदम्। अस्मिन् पदविज्ञाने नानाविधानां पदानाम् अध्ययनं क्रियते। यथा संज्ञा, सर्वनाम, क्रिया, क्रियाविशेषणादिकानां, धातुरूपाणां, शब्दरूपाणां च। पदानि एव भाषायाः मूलभूतानि सन्ति। त्रीणि वाक्यविज्ञानम् अनेकेषां सार्थकानाम् अन्वितानां च पदानां समूहो वाक्यमित्यभिधीयते। योग्यता, आकाङ्क्षा, आसक्तिश्च निरूपणं क्रियते। अत्र वाक्यानाम् ऐतिहासिकं तुलनात्मकम् अध्ययनमपि प्रस्तूयते। चत्वारि अर्थविज्ञानं शब्दार्थयोः शब्दविदः अभेदसम्बन्धं स्वीकुर्वन्ति। अर्थविज्ञानं भाषाविज्ञानस्यातीव महत्त्वपूर्णमङ्गं वर्तते। शब्दानाम् अर्थपरिवर्तनानि, तेषामर्थपरिवर्तनानां कारणानि प्रभृतयो विषयाः अर्थविज्ञानस्य विषयाः सन्ति। भाषायां वर्गीकरणम्। सम्प्रति अस्मिन् संसारे 3 सहस्राणि भाषाः प्रचलन्ते। एतासां सर्वासां भाषाणां द्विधा वर्गीकरणं कृतमस्ति। एकम् आकृतिमूलकं वाक्यानां पदानां च अध्ययनं क्रियते। द्वे पारिवारिकं वर्गीकरणं। भाषायाः पारिवारिकं वर्गीकरणमतीव वैज्ञानिकमस्ति। रचनातत्त्वम्, अर्थतत्त्वं च समानरूपेण आलोच्यते। ध्वनिः, पदरचना, वाक्यरचना, अर्थः, शब्दसम्पत्तिः, स्थानसान्निध्यं च एतेषु पट्सु विषयेषु साम्ये सति भाषायाम् एकः परिवारः भवति। ग भारतीयभाषासु संस्कृतस्य स्थानं। त्रीणि सर्वासां भारतीयभाषाणां कृते संस्कृतभाषा जननीति। भारतीयभाषासु संस्कृतस्य प्रभावः अस्तीति संस्कृतछाया सन्तीति। त्रिवेणीसङ्गमे सरस्वती नदी अन्तर्लीना यथास्ति तथैव संस्कृतभाषा सर्वासु भारतीयभाषासु अन्तर्लीना इति सर्वे स्वीकुर्वन्ति। संस्कृतभाषायाः प्रभावः अत्यधिकः अस्तीति ताभ्यः भाषाभ्यः ज्ञायते। संस्कृतसाहित्य तत्सम्बद्धाः गाथाः, कथाः भारतीयप्रादेशिकभाषासु अनूदिताः। न केवल उत्तरभारतभाषासु अपि च दक्षिणभारतप्रादेशिकभाषासु तमिळभाषां विना अवशिष्टासु भाषासु 80 अथवा 90 पदानि संस्कृतभाषासम्बद्धान्येव। अतः सर्वा प्रादेशिकभाषाः संस्कृतभाषा समुत्पन्ना इति निश्चप्रचं वक्तुं शक्यते। संस्कृतभाषायाः महत्त्वं सुदीर्घमस्ति। मये अनेकानि शास्त्राणि सन्ति। सर्वमेतत् संस्कृतभाषायाः महत्त्वमावेदयते। विश्वस्य समस्तभाषाणाम् उद्गमः संस्कृततः, ग्रीकतः, लैटिनतः मन्युते। संस्कृतम् अनेकभाषाणां जन्मदात्री वर्तते। भाषाविकासक्रमे संस्कृतं प्राचीन आर्यभाषा अस्ति। इयम् एव संस्कृतभाषा आधुनिक आर्यभाषारूपेण विकसितम् अभवत्। घ संस्कृतस्य सांस्कृतिकमहत्त्वम्। चत्वारि भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। सम् इत्युपसर्गपूर्वक कृन्धातोः स्त्रियां तिन् प्रत्यये सते संस्कृतिः इति शब्दः निष्पन्नो भवति। संस्कृतिमूलं संस्कृतं। साहित्यं संस्कृतिवाहकमस्ति। एषा संस्कृतिः न केवलं भारतदेशस्य अपितु समग्रविश्वस्य। सत्य अहिंसादिगुणैः श्रेष्ठा विश्वबन्धुत्वशिक्षिका। विश्वशान्ति सुखाधात्री भारतीया है संस्कृतिः। संस्कृते संस्कृतिज्ञेया संस्कृते सकलाः कलाः। संस्कृते सकलं ज्ञानं संस्कृते केन विद्यते। पंच संस्कृतं भारतीयसंस्कृतेः आत्मा। संस्कृतभाषाया माध्यमेन भारतीयसंस्कृतिः सुप्रतिष्ठिता अस्ति। बालकस्य जननादारभ्य क्रियमाणाः जातकर्म, नामकरण, अन्नप्राशनादि 16 संस्काराः अनया एव भाषया विधीयन्ते। पूजापाठः, यज्ञयागादिक्रियाश्च अस्यां भाषायामेव प्रचलन्ते। संस्करणं परिष्करणं च एतत् आत्मनो संस्कृतिः इत्यभिधीयते। अस्माकं देशस्य विशिष्टपुरुषाणां विचाराः, वेशभूषाः, कार्याणि, आचाराः, यथा तिलकधारणं, शिखासंस्थापनम् अस्माकं संस्कृतौ अन्तर्भवन्ति। संस्कृतिः संस्कृताश्रया, यथा उक्तं कपिलेन। संस्कृतं संस्कृतिर्मूलं ज्ञानविज्ञानवारिधिः। वेदतत्त्वार्थसंजुष्टं लोकालोककरं शिवम्। अतः वक्तुं शक्यते यत् संस्कृतिः संस्कृतम् अनयोर्मध्ये घनिष्ठतरः सम्बन्धः अस्ति। संस्कृतेः संरक्षणाय संस्कृतभाषा अनिवार्या। अस्माकं सभ्यता संस्कृतिश्च संस्कृतग्रन्थेष्वेव दरीदृश्यते। संस्कृतेन सह संस्कृतेः सम्बन्धः यदि विच्छिन्नो भवति तर्हि भारतीयसंस्कृतेः संरक्षणं न भवत्येव। अत एवोक्तम्।
संस्कृतेन सुसम्पन्नं भारतं भारतमुच्यते। संस्कृतेन विना देशः केवलं चण्डेयोच्यते।